श्रीं कालरात्र्यै नमः श्रीं त्रिलोचनायै नमः श्रीं महाकाल्यै नमः श्रीं कपाल्यै नमः श्रीं तस्यै नमः श्रीं महागौर्यै नमः श्रीं तिलोत्तमायै नमः श्रीं काल्यै नमः श्रीं कराल्यै नमः श्रीं विक्रान्तायै नमः श्रीं कामाक्षै नमः श्रीं कामदायै नमः श्रीं शुभायै नमः श्रीं चण्डिकायै नमः श्रीं चण्डरूपायै नमः श्रीं चामुण्डायै नमः श्रीं लिङ्गधारिण्यै नमः श्रीं त्रैलोक्यविजयादेव्यै नमः श्रीं त्रैलोक्यविजयायै नमः श्रीं उत्तमायै नमः श्रीं सिद्धलक्ष्म्यै नमः श्रीं महालक्ष्म्यै नमः श्रीं मोक्षमार्गप्रदायिन्यै नमः श्रीं उमायै नमः श्रीं भगवत्यै नमः श्रीं दुर्गायै नमः श्रीं चण्ड्यै नमः श्रीं दाक्षायण्यै नमः श्रीं परायै नमः श्रीं प्रत्यङ्गिरायै नमः श्रीं धरायै नमः श्रीं वेलायै नमः श्रीं लोकमात्रे नमः श्रीं हरिप्रियायै नमः श्रीं पार्वत्यै नमः श्रीं रमादेव्यै नमः श्रीं ब्रह्मणे नमः श्रीं विद्याप्रदायिन्यै नमः श्रीं अरूपायै नमः श्रीं बहुरूपायै नमः श्रीं चिद्रूपायै नमः श्रीं अनन्तरूपिण्यै नमः श्रीं पञ्चभूतात्मिकायै नमः श्रीं वाण्यै नमः श्रीं पञ्चैकायै नमः श्रीं पञ्चरूपिण्यै नमः श्रीं शक्तिदायै नमः श्रीं पूजितायै नमः श्रीं पङ्क्त्यै नमः श्रीं भुक्तिमुक्तिप्रदायै नमः श्रीं अम्बिकायै नमः श्रीं गायत्र्यै नमः श्रीं सांख्यभूतायै वाचे नमः श्रीं ईश्वर्यै नमः कान्तायै